ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ षट्षष्टितमं दशकं गोपीजनाह्लादनवर्णनम्। उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरभिता जगाथ वाममिव। गगनगतं मुनिनिवहं श्रावयितुं जगितकुलवधूधर्मं धन्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम्। आकर्ण्यते प्रतीपां वाणीमेणीदृशः परं दीनाः मामा करुणासिन्धो परित्यजेत्यति चिरं विलेपुस्ताः। तासां रुदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभ्यः समं प्रवृत्तः यमुनापुलिनेषु काममभिरन्तुम्। चन्द्रकरस्यन्दलसत्सुन्दरयमुनातटान्तवीथिषु गोपीजनोत्तरीयैः आपादितः संसरो न्यषीदस्वम्। सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गानसङ्गैः त्वमङ्गनालोकमाकुलीसकृशे। वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभोरसविवशस्त्वान्तानां कान्तसुभ्रुवामददाः। कन्दलितघर्मशैलेशं कुन्दमृदुस्मेरवक्त्रपाथोजं नन्दसुतत्वां त्रिजगत्सुन्दरमुपगुह्य नन्दिता बालाः। विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम्। राधातुङ्गपयोधरः साधुपरीरम्भ लोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।